वोट करने से पहले चैनल दिव्य के चैनल को सब्सक्राइब करें बेल आइकन को क्लिक करें फिर वोट करने के लिए लाइक करें वो कमेंट करें जय श्री कृष्ण ओम श्री परमात्मने नमः श्रीमद् भगवद गीता अथ द्वादशोध्या अर्जुन उवाच एवं सतत युक्ता ये भक्ता स्वाम ये चाप्यक्षर्म व्यक्तन् तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मान् नित्ययुक्तापासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मताः ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कुटस्थं चलन्ध्रुवं सन्नियेन्द्रियमग्राम सर्वत्र समबुद्धयः सर्व ते च प्राप्नुवन्ति मामेव सर्वभूतैः ते रताः क्लेशोऽधिकत्करस्तेषाम् अव्यक्ता हि सक्तचेतसाम् अव्यक्ता हि गति दघन् देहवब्धिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यैनैव योगेन मानध्यायन्त उपासति तेषामहं समुद्धर्ता मृत्युसंसारसागरात् चिरात्पार्थ मय्या वेशित चेतसां मय्येव मन आधत्वम् मयि बुद्धिर्निवेशय निवशिष्यसि मैयेव अत ऊर्ध्वन्न सञ्चयः अथ चित्तन् समाधातुन न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनुंजय धन्यवाद